प्रशान्तितीर्थवन्दनं च राजुवंशनन्दनं समस्तलोकरञ्जनं नमामि सत्यसायिनम् मुखारविन्दसुन्दरं सुशोभिकौशिकाम्बरं पदाब्जचारुसञ्चरं नमामि सत्यसायिनम् सुकेशदीप्तिवेष्टितं मनोज्ञहस्तचेष्टितम् अभीष्टतुष्टिपुष्टिदं नमामि सत्यसायिनम् चमत्कृतिप्रकाशकं पदागतार्थरक्षकं क्षणाद्विभूतिसर्जनं नमामि सत्यसायिनम् सनातनप्रवर्तकं सुसत्पथप्रदर्शकं विनीतभक्तहर्षदं नमामि सत्यसायिनम् मनुष्यचित्तशोधकं प्रशान्तिसौख्यबोधकं चराचरादिपोषकं नमामि सत्यसायिनम् भवाब्धिभीतिनाशकं त्रिलोकशस्तनायकम् अलभ्यमुक्तिदायकं नमामि सत्यसायिनम् अनन्तमङ्गलाकरं प्रियंकरं शुभंकरं जगत्तमोदिवाकरं नमामि साईमीश्वरम् शरण्यसायिवन्दनं निरन्तरं च चिन्तनं निजात्मनो निवेदनं समर्पणं हि मोक्षदम् समर्पणं हि मोक्षदम् समर्पणं हि मोक्षदम्।